श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीगोपालविंशतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे वृन्दावनचरं वल्लवीजनवल्लभम् जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। वन्दे वृन्दावनचरं वल्लवीजनवल्लभम् जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। वाचं निजाङ्गरसिकां प्रसमीक्षमाणः वक्त्रारविन्दविनिवेशित पाञ्चजन्यः वर्णत्रिकोणरुचिरे वरपुण्डरीके बद्धासनो जयति वल्लवचक्रवर्ती। आम्नाय गन्धिरुदितस्फुरितादरोष्टम् आस्राविलेक्षणमनुक्षणमन्दहासम् गोपालडिम्बवपुषं कुहनाजनन्या प्राणस्तनन्दयमवैमि परं पुमांसम्। आविर्भवत्पणिभृताभरणं पुरस्तात् आकुञ्चितैकचरणं निभृतान्यपादम् दत्तानि मन्थमुखरेण निबद्धताळम् नाथस्य नन्दमवने नवनीतनाट्यम्। हर्तुं कुम्भे विनिहितकरः स्वादुहय्यङ्गवीणम् दृष्ट्वा दामग्रहणचटुलां मातरं जातरोषाम्। पायादिषट्प्रचलितपदो नाभगच्छन्नधिष्ठन् मिथ्या गोपः सपदि नयने मीलयन् विश्वगोप्ता। व्रजयोषितपाङ्गवेधनीयम् मधुराभाग्यमनन्यभोग्यमीडे वसुदेववधूस्तनन्दयं तत् किमपि ब्रह्मकिशोरभावदृश्यम्। परिवर्तितकन्धरं भयेन स्मितपुल्लाधरपल्लवं स्मरामि विटपित्वनिरासकं कयोश्चित् विपुलोलूखलकर्षकं कुमारम्। निकटेषु निशामयामि नित्यम् निगमान्तैरधुनापि मृग्यमाणम्। यमलार्जुनदृष्टबालकेलिं यमुना साक्षिकयौवनं युवानम्। पदवीमदवीयसीं विमुक्तेः अटवी सम्पदमम्बुवाहयन्तीम् अरुणाधरसाभिलाषवंशां करुणां कारणमानुषीं भजामि। अनिमेषनिषेवनीयमक्ष्णोः अजहद्यौवनमाविरस्तु चित्ते कलहायितकुन्तलं कलापैः करुणोन्मादकविभ्रमं महो मे। अनुयायि मनोज्ञवंशनालैः अवतु स्पर्शितवल्लवी विमोहैः अनगस्मितशीरलैरसौमाम् अनुकम्पासरिदम्बुजैरपाङ्गैः। अधराहितचारुवंशनालाः
मकुटालम्बिमयूरपिञ्चमालाः हरिनीलशिलाविभङ्गनीलाः प्रतिभासन्तु ममान्तिमप्रयाणे अखिलानवलोकयामि कालान् महिलाधीनभुजान्तरस्य यूनः अभिलाषपदं व्रजाङ्गनानाम् अभिलापक्रमदूरमाभिरूप्यम् हृदि मुक्तशिखण्डमण्डनो लिखितकेन ममैष शिल्पिना मदनातुरवल्लवाङ्गना वदनाम्भोजदिवाकरो युवा महसे महिताय मौलिना विनतेनाञ्जलिमञ्जनत्विषे कलयामि विमुक्तवल्लवी वलया भाषितमञ्जुवेणवे जयति ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलयशिञ्जा शीतलैर्हस्ततालैः अखिलभुवनरक्षा गोपवेशस्य विष्णोः अधरमणिसुधायाम् अंशवान् वंशनालः चित्राकल्पश्रवसि कलयन् लाङ्गलीकर्णपूरम् बर्होत्तं सस्फुरितचिकुरो बन्धुजीवं ददानः गुञ्जाबद्धामुरसि ललितां धारयन् हारयष्टिम् गोपस्त्रीणां जयति किथव कोऽपि कौमारहारी लीलायष्टिं करकिसलये दक्षिणेऽन्यस्य धन्या अंसे देव्या पुलकरुचिरे सन्निविष्टान्यबाहुः मेघश्यामो जयति ललितो मेखलाधत्तवेणुः कुञ्जापीडस्फुरितचिकुरो गोपकन्याभुजङ्गः प्रत्यालीडस्थितिमधिगतां प्राप्तगाढाङ्कपालिम् पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः वस्त्रायन्त्रप्रणिहितकरो भक्तजीवातुरव्यात् वारीक्रीडानिबिडवसनो वल्लवी वल्लभो नः वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिताम् आस्थितकुन्दशाखाम् सव्रीडाभिस्तदनुवसने थाभिरभ्यर्थमाने कामी कश्चित् करकमलयो अञ्जलिं याचमानः वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिताम् आस्थितकुन्दशाखाम् सव्रीडाभिस्तदनुवसने थाभिरभ्यर्थमाने कामी कश्चित् करकमलयो अञ्जलिं याचमानः इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम् इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।